इरुम्बियप्प अनुग्रहञ्चिन पूर्वदिनचर्या सौम्यजा देवराज देवराजगुरुं वन्दे दिव्यज्ञानप्रदं शुभम् अङ्के कवेरकन्यायाः तुङ्गे भुवनमङ्गले रङ्गे धाम्नि सुखासीनम् वन्दे वरवरं मुनिं मयि प्रविशति श्रीमन् मन्दिरं रङ्गशायिनः पत्युः पदाम्बुजं द्रष्टुम् आयन्तम् अविदूरतः सुधानिधिमिव स्वैर स्वीकृतोदग्रविग्रहम् प्रसन्नार्कप्रतीकाशप्रकाशपरिवेष्टितं पार्श्वतः पाणिपद्माभ्याम् परिगृह्य भवत्प्रियौ विन्यस्यन्तं शनैरङ्घ्री मृदुलौ मेदिनीतले अम्लानकोमलाकारम् आताम्रमिमलाम्बरम् आपीनविपुलोरस्कम् आजानुभुजभूषणम् मृणालतन्तुसन्तानसंस्थानद्धवलत्विषः शोभितं यज्ञसूत्रेण नाभिबिम्बासनाभिना अम्बोजबीजमालाभिः अभिजातभुजान्तरम् ऊर्ध्वपुण्ड्रैरुपश्लिष्टम् उचितस्थानलक्षणैः काश्मीरकेसरस्तोम कडारस्निग्धरोचिषा कौशेयेन समिन्धानं स्कन्धमूलावलम्बिना मन्त्ररत्नानुसन्धान सन्ततस्फुरिताधरं तदर्थतत्त्वनिध्यान सन्नद्धपुलकोद्गमम् स्मयमानमुखाम्भोजं दयमानदृगञ्चलं मयि प्रसादप्रवणं मधुरोदारभाषणम् आत्मलाभात् परं किञ्चित् अन्यन्नास्तीति निश्चयात् अङ्गीकर्तुमिव प्राप्तम् अकिञ्चनमिमं जनम् भवन्तमेव पश्यन् पश्यन्वश्येन चेतसाः मुने वरवरस्वामिन् मुहुस्वामेव कीर्तयन् त्वदन्यविषयस्पर्श विमुखैरखिलेन्द्रियैः भवेयम् भवदुःखानाम् असह्यानाम् अनास्पदम् परेद्युः पश्चिमे यामे यामिन्याः समुपस्थितेः प्रबुद्ध्यशरणम् गत्वा परां गुरुपरम्पराम् ध्यात्वा रहस्यत्रितयम् तत्त्वयाथात्म्यतर्पणम् परव्यूहादिकान् पत्युः प्रकारान् प्रणिधाय च ततः प्रत्युषशिस्नात्वा कृत्वा क्रियाः यतीन्द्रचरणद्वन्द्वः प्रवणेनैव चेतसा अथरङ्गनिधिं सम्यक् अभिगम्य निजं प्रभुं श्रीनिधानं शनैस्तस्य शोधयित्वा पदद्वयम् ततस्तत्सन्निधिस्तम्ब मूलभूतलभूषणं प्राङ्मुखं सुखमासीनं प्रसादमधुरस्मितं भृत्यैः प्रियहितैकाग्रैः प्रेमपूर्वमुपासितं तत्प्रार्थनानुसारेण संस्कारान् संविधाय मे अनुकम्पापरिवाहैः अभिषेचनपूर्वकम् दिव्यं पदद्वयं दत्वा दीर्घं प्रणमतो मम साक्षात्फलैकलक्ष्यत्वप्रतिपत्तिपवित्रितम् मन्त्ररत्नं प्रयच्छन्तं वन्देः वरवरं मुनिम् ततः विनिर्गत्य भृत्यैः नित्यानपायिभिः श्रीरङ्गमङ्गलम् द्रष्टुम् पुरुषम् भुजगेशयम् महति श्रीमतिद्वारे गोपुरम् चतुराननं प्रणिपत्य शनैरन्तः प्रविशन्तं भजामि देवी गोदायति रङ्गश्रृङ्गम् सेनानाथो विहगवृषभः श्रीनिधिः सिन्धुकन्या भूमा नीला गुरुजनवृतः पूरुषश्चेत्यमीषाम् अग्रे नित्यम् वरवरमुनेरङ्घ्रियुग्मम् प्रपद्ये मङ्गलाशासनम् कृत्वा तत्र तत्र यथोचितम् धाम्नस्तस्मात् विनिष्क्रम्य प्रविश्य स्वम् निकेतनम् अधः श्रीशैलनाधार्य नाम्निः श्रीमतिमण्टपेः तदङ्घ्रिपङ्कज द्वन्द्वच्छायामध्यनिवासिनाम् तत्त्वम् दिव्यप्रबन्धानां सारं संसारवैरिणाम् सरसंसरहस्यानाम् व्याचक्षाणम् नमामितम् ततस्वचरणाम्भोज स्पर्शसम्पन्नसौरभैः पावनैरर्थिनस्तीर्थैः पावयन्तम् भजामितम् भजामितं। पश्चात् पश्चात विधाय च प्रसादपात्रं मां कृत्वा पश्यन्तं भावयामि तं ततश्चेतस्समाधाय पुरुषे पुष्करे क्षणे उत्तम् सितकरद्वन्द्वम् उपविष्टमुपह्वरे अब्जासनस्थमवदातसुजातमूर्तिम् आमीलिताक्षमनुसंहितमन्त्ररत्नम् आनम्रमौलिभिरुपासितमन्तरङ्गैः नित्यं मुनिं वरवरं निभृतो भजामि ततः शुभाश्रये तस्मिन्निमग्नं निभृतं मनः यतीन्द्रप्रवनं कर्तुं यतमानं नमामि